एतानि पदानि सुलभं कदाचित् बहिः पश्यामः चेत् तेण्डुल्कर् तत्र लिखन्तु। नैके यशस्विषु जनाः भरताम्बिकायाः ऐपीय संचित भुवौ किं भोः ऐपीयं किमिति इति चेत् ई नाम लक्ष्मीः, एकाक्षरं भवति, ई नाम लक्ष्मीः, अत एव तत्र श्रीसूक्ते भवति तां पद्मिनीं ईं शरणमहं प्रपद्ये इति खलु। अतः ई इति वर्णेन लक्ष्मीः सम्बुध्यते। एवञ्च ईं पाति इति ईपः भवति विष्णुः, तस्य भावः भवति ऐपीय छप्रत्ययः। ऐपीय नाम विष्णुः 10 अवतारान् स्वीकृत्य अस्यामेव भूमौ तत्र सञ्चारं कृतवान्। तादृशे तत्र देशविशेषे ऐपीय संचित भुवौ भुवि, ऐपीय संचित भुवि, ऐपीय संचित ऐपीय ई आदेशः छप्रत्ययस्य। अस्तु ऐपीएस् आगतं, तदर्थम् अयं परिश्रमः। ऐपीय संचित भुवि प्रकटप्रवीणाः। संचितपाठापेक्षया सङ्गतपाठं साधुं मन्ये। एवं महोदय, अवश्यम्। ऐपीय संगत भुवि प्रकटप्रवीणाः। ऐपीएस् आगतम्। ऐपीय संगत भुवि प्रकटप्रवीणाः। अनन्तरं भवान् तु अस्माकं विश्वविद्यालयस्य छात्रः। अत्र पुरुषाणां कृते छात्रावासाः सन्ति, छात्रावासाः महिलानां कृते अपि वर्तन्ते। महिला छात्रावासाः कति सन्ति नामानि वदतु किञ्चित्। भवतः विश्वविद्यालयस्य छात्रः एवं भवता वक्तव्यं। किन्तु अयं मम विषये असमीचीनः प्रश्नः, यतोहि अहं लोकल् जनः। यतोहि छात्रावासे न वसामि एव, न गच्छामि एव। अतः यद्यपि ब्रह्मचारी शतमर्कटो नास्ति। अतः एवञ्च तत्र व्यवस्था अपि परिवर्त्यमाना अस्ति खलु। तत्र बालिकानां छात्रावासविषये यत्किमपि वदामः पुनः कोलाहलः। सप्ताहद्वयात् पूर्वमेव सर्वेपि तत्र बहु कोलाहलवन्तः आसन् अस्माकं बालकाः छात्रावासिनः। अतः अहं नान्तर्भवामि। भवन्तं सङ्कटे पातयितुम् इच्छति। अधुना मन्दाक्रान्त। हे विद्वांसो जयत जयत प्रीत पीयूष विद्याः। हे विद्वांसो जयत जयत प्रीत पीयूष विद्याः। प्रीत पीयूष विद्याः। चन्द्रः तस्य गृहं प्रति नाम सागरं प्रति आगतान् भवतः सर्वान् अपि कथं भाषते इति खलु अंशः। एवम् उत्तुंगैस्तैः महोदय
उत्तुङ्गैस्तैः उत्तुङ्गैस्तैः जलधिकलनाभङ्गभङ्गैः समानाः उत्तुङ्गैस्तैर्जलधिकलनाभङ्गभङ्गैः समानाः जलधिकलना अभङ्गभङ्गैः समानाः भवन्तः सर्वेपि कीदृशाः नाम जलनिधौ नाम समुद्रे उत्पतन्तः तत्र तरङ्गाः ये भवन्ति तैः सदृशाः उत्तुङ्गाः इत्यर्थः नाम यत्र उच्चैः भवितुम् आवश्यकं तत्र भवन्ति यत्र नम्रतया भवितुम् आवश्यकं एवं नम्रतया नीचैः अव्ययं पुनः नीचैः यतः अवधानवर्य भङ्गशब्दस्य आम्रेडनं जातं खलु एवं। तत्र भङ्गः तादृशाः भवन्तः इति तत्र चन्द्रः मनुते उत्तुङ्गैस्तैर्जलधिकलनाभङ्गभङ्गैः समानाः इति मन्दाक्रान्ताय द्वितीयपादः। अधुना न्यस्ताक्षरीं प्रत्यागच्छामः। प्रथमपादे प्रथमवर्णः वि समाप्तः। तत्र युगादिपर्वणः विषयः विस्तीर्ण नूत्नतर पल्लवशोभिशाखम् विस्तीर्ण नूत्नतर पल्लवशोभिशाखम् तथैव तत्र अधुना द्वितीयपादे षष्ठमक्षरं खलु च एव अनन्तरं तृतीयपादे एकादशे तम् अनन्तरम् अष्टमे ताम् एव नाम किमर्थम् एते तं ताम् इति दत्तवन्तः इति चेत् अहं मार्दङ्गिकः मृदङ्गं वादयामि अतः तं ताम् एतादृशान् शब्दान् दत्तवन्तः नास्ति चेत् तत्र अप्रस्तुतस्थानीयः पार्श्वस्थः चिन्तयन्ति सम्यक् पूरणं न भवति चेत् तन्ताम् इति वा भाषायां तन्तां तथा वा एवम् अवश्यम् अधुना द्वितीयपादे षष्ठमक्षरं भवति च षड्भिरसैश्च षड्भिः रसैः षड्भिरसैश्च वदामि महोदय अनन्तरमपि चकारः अस्ति एकं चकारं सः पृष्टवान् अस्ति भवान् चकारद्वयं ददाति षड्भिरसैश्च चरितार्थपदार्थयुक्तम् युगादिपर्वणः सन्दर्भे कश्चन पदार्थः क्रियते अवलेहरूपेण सः भवति षड्भिः रुचिभिः संयुक्तः अतः तस्य प्रसादत्वेन स्वीकरणम् अवश्यं युगादिपर्वणि कर्तव्यम् अतः तत्र षड्भिरसैश्च चरितार्थपदार्थयुक्तम् द्वितीयपादे षष्ठमक्षरमागतं चकारः अवधानिनः आं महोदय काचित् अपूर्वा कादम्बिनी अस्ति इति श्रूयते एवं कुत्र अस्ति इति न प्रष्टव्यम् एवमेव भवन्तः जानन्ति वयं जानीमः पुनः मरुभूमौ सरित्स्रोतः इति एवम् आचार्यैः समस्या दत्ता एवं भवतां तु असमस्या दत्ता एवमेव तर्हि स्रोतसः अभावः कुतः इति ज्ञायते खलु एवं
कादम्बिन्या खलु कादम्बिनी न भवति चेत् स्रोतसः अभावः एवम् अतः कादम्बिनीम् आश्रित्य पद्यमेकं भवतु इति अधुना सहृदयाः सञ्जाताः छन्दो न निर्दिष्टवन्तः सम्यक्। वस्तुतः आशुकवितायामपि छन्दसः निर्देशः निषिद्धः एव, किन्तु अस्माकं सखा खलु अतः तेलुगु अवधाने वा संस्कृतावधाने वा, यतोहि आशु पद्यं खलु तत्क्षणे वक्तव्यम्, एवञ्च तम् अंशं शृण्वन्नेव अवधानी तत्र मनसि छन्दः निर्देशयति, एवञ्च पद्यमपि निर्माति च अंशं शृण्वन्नेव। अतः छन्दसः निर्देशः आशुकवितायां न भवति। एवम् अधुना कादम्बिन्याः वर्णनं। एवमेव कादम्बिनी मेघमाला एवम् एवमेव। प्रावृत्काल विजृंभमाण जलद प्रागल्भ्य संशोभिता। प्रावृत्काल विजृंभमाण जलद प्रागल्भ्य संशोभिता। प्रावृत्काल विजृंभमाण जलद प्रागल्भ्य संशोभिता। नीलाकाश विनील कारण परा। वस्तुतः आकाशः नीलः, तथापि तस्य विनीलतां पुनः कल्पयितुं कारणभूता भवति। नीलाकाश विनील कारण परा। सौदामनी भासुरा। सौदामनी भासुरा। इयम् आशुकविता इति कृत्वा चत्वारः पादाः युगपदुच्यन्ते। सौदामनी भासुरा एवञ्च सौदामनी भासुरा। नीलाकाश विनील कारण परा सौदामनी भासुरा। इदं छन्दः भवति शार्दूल विक्रीडितम्। सौदामनी भासुरा। नैजाराव घुमङ्घुमायित नभः कल्लोलिनी मण्डला। नैजाराव घुमङ्घुमायित नभः कल्लोलिनी मण्डला। नभः कल्लोलिनी भवति आकाशगंगा। नैजाराव घुमङ्घुमायित नभः कल्लोलिनी मण्डला। नैजाराव घुमङ्घुमायित नभः कल्लोलिनी मण्डला। सस्यानां हितकारिणी
च शुभदा कादम्बिनी राजते सस्यानां हितकारिणी च शुभदा कादम्बिनी राजते। अधुना छन्दोभाषणम्। अवधाने भवतः अवधाने तावत् चिक्रोडः एकः आगतः पुनः इतः प्राक् पद्यमासीत् शार्दूलविक्रीडिते किं जन्तूनाम् आश्रयः अस्ति वा? चिक्रोडो भरताय तूर्न गतिमान् आयाति रामाज्ञया चिक्रोडो भरताय तूर्न गतिमान् आयाति रामाज्ञया किं वा मर्कटसैनिका यदि तथा सम्प्राप्नुयुस्ते गृहे किं वा मर्कटसैनिकाः यदि तथा सम्प्राप्नुयुस्ते गृहेण ते गृहे पूर्वार्थं दत्तम् उत्तरार्थं पूरणीयम्। सन्त्येवन्ननु ब्रह्मचारी कृतयो नैके सभामण्डपे सन्त्येवन्ननु ब्रह्मचारी कृतयो तत्र रेफः तस्य विकल्पेन तत्र आघातः अतः सन्त्येवन्ननु ब्रह्मचारी कृतयो नैके सभामण्डपे प्रोद्यद्वानरकोटि सदृशाः प्रोद्यद्वानरकोटि सदृशाः श्रीराम भक्ताभृशम्। अतः यद्यपि नाम ते वानराः कीदृशाः रामायणवानराः न तु कलियुगवानराः एते सर्वेपि रामायणवानरसेनायां भूत्वा वानरसेनायां भूत्वा आगताः अस्मिन् जन्मनि अतः श्रीरामभक्ताभृशम्। अधुना मानदश्रेष्ठाय धन्यवादः। भवान् तु द्रष्टुं बहु सौम्यरूपं वर्तते भवतः तत्र किं कारणं भवेत् सौम्यतायाः कारणं किं भवद्दृष्ट्या का सा सौम्या अधुना तत्र किं भवति अधुना तत्र वसन्तकालः प्राप्स्यते तत्र सुमानां कालः भवति पुष्पाणाम् अतः अहं सुमस्य भावेन सौम्येन दृश्ये स्याम् अतः सुमभावः कालप्रभावः अतः सुमस्य भावः अत्र सौम्यम् सौम्या नास्ति दीर्घा नास्ति नाम भवन्तः मदपेक्षया ज्येष्ठाः अतः भवताम् आलोचनाः तादृशाः स्युः किन्तु मम तु केवलम् अवधान वनितायाः चिन्तनं कवितावनितायाः चिन्तनं अनेन द्वितीया वृत्तिः समाप्ता। एतावत्पर्यन्तं बहु सम्यक्तया अवधानं सम्पन्नं सर्वेपि सहृदयाः रसानुभूतिं कृतवन्तः। समयः अपि अस्मान् निरुणद्धि अतः अहम् अनुरुन्धे अवधानिमहोदयम् एवं प्रष्टुंश्च वयं पादद्वयमपि मिलित्वा इदानीम् अग्रिमविषयः आवर्तिद्वयमपि इदानीं मिलित्वा भवति। नियोजकानां सूचनया तत्र आवृत्तिद्वयमपि युगपदेव क्रियते अतः येन पादभङ्गः नास्ति रसास्वादभङ्गोऽपि नास्ति। तत्र निषेधाक्षरीं प्रति पुनः वयम् आगच्छामः। तत्र नमो भावितभव्याख्या देशसम्पत्कलामल इति पादद्वयम् उक्तम्। अत्र
आदिमवर्णं भवान् स्वीकर्तुमर्हति। न पुनः नकारः नव्य इति पदे न महोदय दीर्घं नास्ति नव्य तावदेव। महोदय नकारः यकारः निषिध्यते। रे नरे न रे शकारः निषिध्यते। नरेन्द्र भवन्तमत्र अनुमन्तुं नकारस्य निषेधः कर्तुम् इष्टः, परन्तु सः समुचितः नास्ति। अतः नरेन्द्र अनन्तरवर्णः मकारः निषिध्यते। अवश्यं महोदय। मकारः निषिद्धः। चतुर्थपादे भवान् स्वेच्छाम् आचरतु। तत्र अहं विघ्नकरः न स्याम्। पापाने नरेन्द्र पा तकारः निषिध्यते। पालः नाम राजा। सः नरपालः वा नरेन्द्र? नरेन्द्र पाल इति सम्बुद्धिद्वयं महोदय। नरेन्द्र इति तस्य नाम, पाल इति सम्बोधना। सम्यक् भवान् युक्तिसहस्रं वहति सकृत् बुद्धौ। सम्यक् वर्तते। नरेन्द्र पाल ककारः निषिध्यते। ये पालये अनन्तरं वर्णं स्वीकरोतु भवान्। पालयेस्त्वं नकारः निषिध्यते। हि चतुर्थं पादं पूरयतु स्वेच्छया। नरेन्द्र पालयेस्त्वं हि भारतं शतहायनम्। नरेन्द्र पालयेस्त्वं हि भारतं शतहायनम्। शोभनं वस्तुतः महता प्रतिभा वैभवेन निषिद्धाक्षरी सम्यक् प्रकारेण साधिता तत्र अवधानेन। एवं अनन्तर अंशाः अपि तथैव दिग्विजयेन तत्र सम्पाद्यन्ते। नमो भावित भव्यात्मा भव्याख्या नमो भावित भव्याख्य देश संपत् कलामल नरेन्द्र पालयेस्त्वं हि भारतं शतहायनम्। अनन्तरं समस्या मरुभूमौ सरित्स्रोतः भारती करुणाभूत्या वधाने गम्यगोचरे
मरुभूमौ सरित्स्रोतः इति समस्या। तत् चतुर्थपादे एव स्थापयामः। सरित्स्रोतः इति चतुर्थपादे भवितुं नार्हति। छन्दोभङ्गः अत एव अतः तृतीयपादे एव स्थापयामः। तत्र चतुर्थपादे एवं भारती करुणाभूत्या वधाने गम्यगोचरे मरुभूमौ सरित्स्रोत मरुभूमौ सरित्स्रोतः मरुभूमौ सरित्स्रोत इवायाति पदावलिः मरुभूमौ सरित्स्रोत इवायाति पदावलिः। अधुना पश्यन्तु IKS इति दत्तवन्तः ITEP इति उक्तवन्तः IAS इत्युक्तवन्तः IPS इत्युक्तवन्तः। एतादृशेऽस्मिन् अवधाने अगम्यगोचरे पदावलिः कथम् आयाति तत्र अवधानिनः वक्तुम्। अतः मरुभूमिः अस्ति तत्र अवधानवेदी, किन्तु भारत्याः करुणाभूतिः यदि भवति, करुणा ऐश्वर्यं यदि भवति, मरुभूमौ यथा तत्र सरित्स्रोतः आयाति तथा अवधाने अपि पदावलिः आयाति इति दृष्टान्तत्वेन समस्या पूरिता। मरुभूमौ सरित्स्रोत एवं भारती करुणाभूत्या वधाने गम्यगोचरे मरुभूमौ सरित्स्रोत इवायाति पदावलिः। एवं समस्या सम्पूरिता। अधुना दत्तपदी IKS तत्र IPS आगताः। अधुना वयम् आगच्छेम, ITEP जनाः आगच्छेयुः, एवञ्च IAS आगच्छेयुः। एवम् नैके यशस्विषु जनाः भरताम्बिकायाः ऐपीयसङ्गतभुवि प्रकटप्रवीणाः ऐपीयसङ्गतभुवि प्रकटप्रवीणाः ITEP खलु? भवान् भवतः युक्तिं किञ्चित् वर्णविक्रियामपि साधयति। किमपि मैच फिक्सिंग नास्ति, व्याकरणविशेषः तावदेव। ITEP एवञ्च IAS। IAS कष्टसाध्यं नास्ति तत्र एवमेव जलधिमथनवेळा विषमावश्यकम् अमृतमावश्यकं निर्णेतव्यम्। पश्यतु, प्रतिभायाः स्वरूपं भिन्नं भिन्नम् अस्मासु परिलक्ष्यते, अतः समयः तत्र अपेक्षितः। कोऽपि क्लेशः नास्ति, अवधानेन अपेक्षितः समयः दीयतां दीयेत। प्रकटप्रवीणाः
రాజంతి రాజంతి మిత్ర రామ इत्येव स्थापयामः तेषां नाम तदेव खलु राजन्ति राम अयि राजन्ति राम अयि ये सफलीकृतास्ते राजन्ति राम अयि ये सफलीकृतास्ते IAS IAS ऐ इत्येव किमस्ति ऐ कः आ इ इत्यस्य एव खलु सत्यं ये सफलीकृतास्ते ऐ ये सफलीकृतास्ते IAS तद्गीतमैट्टपरमम् तद्गीतम् ऐट्ट ईडस्तुतौ इति धातुः ईट्टे इति तत्र लङ् प्रथमपुरुष एकवचनम् ऐट्ट परमम् ऐट्ट ऐट्ट टेप् इति एव न वक्तव्यं टप् इत्यपि वक्तव्यं वक्तुं शक्यते ऐटप् यतोहि यकारः नास्ति तद्गीतमैट्टपरमम् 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 ननु तान् समस्तान् नाम पूर्व पादेषु त्रिषु ये उक्ताः तान् सर्वानपि वन्दे मातरं गीतमेव तत्र स्तुतिम् अकरोत् खलु अतः तद्गीतमैट्टपरमम् ननु तान् समस्तान् नैके यशस्विसु जनाः भरताम्बिकायाः नैके यशस्विसु जनाः भरताम्बिकायाः अनन्तरं IPS भुवि प्रकटप्रवीणाः भुवि प्रकटप्रवीणाः एवञ्च राजन्ति राम अयि ये सफलीकृतास्ते राजन्ति राम अयि ये सफलीकृतास्ते
తద్గీతమైట్ట పరమం ననుతాన్ సమస్తాన్. తద్గీతమైట్ట పరమం ననుతాన్ సమస్తాన్. अधुना मन्दाक्रान्तान् प्रति आगच्छामः. हे विद्वांसो जयत जयत प्रीत पीयूष विद्याः. हे विद्वांसो जयत जयत प्रीत पीयूष विद्याः. एवञ्च उत्तुङ्गैस्तैर्जलधि कलनाभङ्गभङ्गैः समानाः. अभंगभंगैः समानाः. एवं आकाशेऽहं स्थितिगतियुतो. आकाशेऽहं स्थितिगतियुतो. जात एवं कलंकी. जात एवं कलंकी कुतः इति वक्ष्यम्. आकाशेऽहं स्थितिगतियुतो. आकाशेऽहं स्थितिगतियुतो जात एवं कलंकी. आकाशेऽहं स्थितिगतियुतो जात एवं कलंकी. किंचेद्यूयं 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 प्रसरत भुवि. किंचेद्यूयं प्रसरत भुवि. प्राज्ञतां निष्कळङ्काः. किंचेद्यूयं प्रसरत भुवि प्राज्ञतां निष्कळङ्काः. अहं भोः छात्राः सर्वे अहं चन्द्रः किं कृतवान्? आकाशे स्थितवान्. किन्तु कः उपयोगः? केवलं प्रकाशः दीयते, तदपि रात्रवेव दीयते. किन्तु भवन्तः किं कुर्वन्ति? अतः अहं मम किं जातं? कलङ्कः जातः. मम कश्चन कलङ्कः आगतः, अपप्रथा आगता. किन्तु भवन्तः भुवि स्थित्वा एतस्मिन् विद्यावारिधौ तत्र उत्तीर्य भवन्तः सर्वे प्राज्ञतां नाम विद्यां प्रसारयन्तु. तेन निष्कलङ्काः भवन्तु इति चन्द्रः भाति. यद्यप्यहं कलङ्की तथापि भवन्तः विद्याप्रकाशं प्रसार्य भवन्तः निष्कलङ्काः भवन्तु, निष्कलङ्ककीर्तिमन्तः भवन्तु इति चन्द्रस्य आशा वर्तते. एवं किञ्चेद्यूयं एवं किञ्चेत् नाम अन्तर्गर्भितन्यर्थत्वेन एवं प्रेरणार्थः तत्र स्पष्टः. एवं किंचेद्यूयं वितरत भुवि प्राज्ञतां निष्कलङ्काः.
पुनः एकवारं पद्यं। हे विद्वांसो जयत जयत प्रीत पीयूष विद्याः उत्तुङ्गैस्तैर्जलधिकलनाभङ्गभङ्गैः समानाः अभङ्गभङ्गैः समानाः आकाशेऽहं स्थितिगतियुतो जात एवं कलङ्की किञ्चेद्यूयं वितरत भुवि प्राज्ञतां निष्कलङ्काः। अधुना न्यस्ताक्षरी पादद्वयं समाप्तम्। अधुना तृतीयपादे 11 तमम् अक्षरम् 11तमम् अक्षरं भवति तम्। 11 अक्षरं भवति तम्। विस्तीर्ण नूत्नतर पल्लवशोभिशाखम् विस्तीर्ण नूत्नतर पल्लवशोभिशाखम् षड्भीरसैश्च चरितार्थपदार्थयुक्तम् षड्भीरसैश्च चरितार्थपदार्थयुक्तम् एवञ्च षड्भीरसैश्च चरितार्थपदार्थयुक्तम्। साहित्य गीत कलना पादस्य पूर्णोच्चारणं कलना न ककारस्थाने अन्य साहित्य गीत कलना यादृशी भावना यस्य सिद्धिर्भवति तस्य जपमेव क्रियते अस्माभिः। साहित्य गीत एवं वदामः। साहित्यगीत सुवचो भरितम् एकादश अक्षरम् आगतं खलु। साहित्यगीत भवन्तः गणयन्ति खलु भवत्यः एवं साहित्यगीत सुवचो भरितम् त्रिलिङ्गम् युगादिः नाम त्रिलिङ्गदेशस्य पर्व। नाम यद्यपि बहुषु तत्र राज्येषु आचर्यते तथापि युगादिः त्रिलिङ्गदेशे नाम तेलुगु प्रान्ते इत्यर्थः। नाम तेलुगु इत्यस्य त्रिलिङ्ग शब्दात् तस्य शब्दस्य निष्पत्तिः। अतः त्रिलिङ्गदेशे नाम आन्ध्रदेशे चिह्नितं पर्व। तत्र किं भवति 11 अक्षरम् आगतं तम्। तत्र किं भवति साहित्यगीतसुवचो भरितं युगादिपर्वणः सन्दर्भे कविसम्मेलनानि एवञ्च गान तत्र विशेषाः कार्यक्रमाः तत्र आयोज्यन्ते तत्र विशिष्टतया। कविसम्मेलनस्य इतोपि महत् तत्र आधिक्यं वर्तते आन्ध्रदेशे युगादिपर्वणः सन्दर्भे। अतः साहित्यगीतसुवचो भरितं त्रिलिङ्गम् साहित्यगीतसुवचो भरितं त्रिलिङ्गम्। अधुना अष्टमम् अक्षरं खलु। अष्टमम् अक्षरं ताम्।
संवत्सरादि तनुताम् संवत्सरादि तनुताम् महोदय आगतम् अष्टममक्षरं भवति ताम् संवत्सरादि तनुताम् संवत्सरादि तनुताम् संवत्सरादि तनुताम् विजयं जनेभ्यः संवत्सरादि तनुताम् विजयं जनेभ्यः। अतः संवत्सरादि इत्यनेन युगादि इत्यागतम्। भवान् विशेष्य निघ्न प्रयोगं कृतवान् वा? संवत्सरादि महोदय आदिशब्दः सुपर्व इति तथा पर्वशब्देन सह भवान् कदाचित् तत्र योगं कल्पयेत् इति चिन्तनम्। संवत्सरादि तनुतां विजयं सुपर्व हा नाम चिन्तितम् आसीत् किन्तु आदि इत्यनेन आगतमिति चिन्तितम् एवम् संवत्सरादि तनुतां विजयं सुपर्व। परन्तु भवान् विशेष्यं निघ्नित्वापि प्रयोक्तुं एवम् निघ्न्य अपि प्रयोक्तुमर्हति। शोभनं। संवत्सरादि तनुतां विजयं सुपर्व। सम्पूर्णः श्लोकः भवति। विस्तीर्णनूत्नतरपल्लव शोभिशाखं विस्तीर्णनूत्नतरपल्लव शोभिशाखं षड्भिरसैश्च चरितार्थपदार्थयुक्तं षड्भिरसैश्च चरितार्थपदार्थयुक्तं साहित्यगीतसुवचो भरितं साहित्यगीतसुवचो भरितं त्रिलिङ्गं साहित्यगीतसुवचो भरितं त्रिलिङ्गं संवत्सरादि तनुतां विजयं सुपर्व। एवं कुर्मः एवम् आशु अवधानिनः मैच फिक्सिंग इति उक्तं मैच फिक्सिंग एवं मैच फिक्सिंग T20 मैच कथयतु भवान् पद्यरूपेण वत्स। वस्तुतः क्रिकेट पश्यन्ति खलु? एवम् एवं ह्यः इंडिया वर्सेस जिम्बाब्वे। एवम् अभिषेक शर्मा भवन्तः अपि शर्माणः सोऽपि शर्मा एवम् एवं सः अर्धशतकं ताडितवान् एवं खलु? अभिषेकस्य अभिषेकः सञ्जातः। अस्मिन् विषये पद्यम् एकं भवेत्। अर्धशतकाभिषेकः एवम् अर्धशतकं प्राप्तवान् वा? एवं कृतवान् एवमेवं ततः फ्राम् 3 गोल्डन डॉग्स। एवमेवं तत् इतोपि प्रश्नः विद्यते? एवं समाप्यते चेत् आरभे इति एवं पद्यानि कन्दुकानीव पद्यानि कन्दुकानीव कुर्वेऽहं शतकं गृहे पद्यानि कन्दुकानीव कृते कुर्वेऽहं शतकं गृहे पद्यानि कन्दुकानीव कुर्वेऽहं शतकं गृहे। तथापि
एवं वदामः। पद्यानि कन्दुकानीव कुर्वेऽहं शतकं गृहे। अभिषेकोऽकरोत् अर्धम्। अभिषेकः अकरोदर्थम्। तथापि नास्ति, एवं वदामः इति उक्तवान् खलु, अतः तथापि इति निष्कासितव्यम्। अभिषेकोऽकरोदर्थम्। एकं देहो मनोबरं। सः तदर्धशतकं तु दैहिकम् अर्धशतकं, मम शतकं तु मानसिकम् शतकं भवति। अतः एकं देहो मनोपरं, एकं देहं मनोपरं। पद्यानि कन्दुकानीव करोति खलु भो गृहे सभागृहेऽपि कः क्लेशः रञ्जयामो यशस्विनम्। पशवः बहवः आगताः, बहवः पशवो विदिताः किल रे, बहवः पशवो विदिताः किल रे, कथयामि कथं कथयेस्त्वमिति। कथयामि कथमिति कथयेः प्रश्नः। काकस्य कति वा दन्ताः, काकस्य कति वा दन्ताः। अहमेकाकी बालकः, अहमेकाकी बालकः, अतः बहिः न भवामि। गजस्य गुलिकापि वा, गजस्य गुलिका का वा, गजस्य गुलिका का वा। पुनः गजस्य गुलिका का वा। कुंभे दंड सूची प्रहारकम। कुंभे सूची प्रहारकम। गजस्य गुलिका का नाम गजः कथं वचः शृणोति अस्माकम् इति चेत् सूची प्रहारेण कुंभस्थले सः वाहकः तत्र प्रहारं करोति चेत् तदा शृणोति खलु। एवं रूपेण तत्र पद्यानि सर्वाणि अपि सम्पूर्णानि। अधुना धारणासभा क्रियते। तत्र धारणायां तत्र आदिम प्रश्नपञ्चकस्य पद्यानि धार्यन्ते। तत्र प्रथमं निषिद्धाक्षरी, प्रष्टारः मान्याः मद्गुरवः आचार्याः चन्दनाल नागराजमहोदयाः, तैः नरेन्द्रमोदी महोदयम् अधिकृत्य पद्यं वक्तव्यमिति निर्दिष्टं। पद्यं भवति। नमो भावितभव्याख्या देशसम्पत्कलामल नरेन्द्र पालयेस्त्वं हि भारतं शतहायनम्। अपरं समस्या भवति, समस्यापूरणं। तत्र प्रष्टारः मान्याः सोमनाथदासवर्याः ते मरुभूमौ सरित्स्रोतः इति समस्यां दत्तवन्तः। पूरणं भवति। भारती करुणाभूत्या, भारती करुणाभूत्या वधाने गम्यगोचरे, भारती करुणाभूत्या वधाने गम्यगोचरे, मरुभूमौ सरित्स्रोतः इवायाति पदावलिः। तृतीयं भवति दत्तपदी। तत्र प्रष्टारः भवन्ति रामतिरुमलरेड्डी महोदयाः। ते IKS, ITEP, IAS, IPS इति तत्र चतस्रूः पदवीः मह्यं दत्तवन्तः। वाचा तत्र तानि पदानि उपयुज्य वन्दे मातर गीतस्य वैभवं वक्तुम् आदिष्टवन्तः।
पद्यं भवति नैके यशस्वी सुजना भरताम्बिकायाः नैके यशस्वी सुजना भरताम्बिकायाः ऐपीयसङ्गत भुवि प्रकट प्रवीणाः ऐपीयसङ्गत भुवि प्रकट प्रवीणाः राजन्ति राम ऐ राजन्ति राम अय्ये सफलीकृतास्ते राजन्ति राम अय्ये सफलीकृतास्ते तद्गीतमैट्ट परमं ननु तान् समस्तान् अपरं वर्णना तत्र प्रष्टारः भवन्ति मान्यः यशवन्तदीक्षित महोदयः ते मन्दाक्रान्ता छन्दसि चन्द्र सम्भाषणं सर्वैः छात्रैः सह विद्यावारिधि छात्रैः सह वर्णयितुम् आदिष्टवन्तः। हे विद्वांसो जयत जयत प्रीत पीयूष विद्याः हे विद्वांसो जयत जयत प्रीत पीयूष विद्याः उत्तुङ्गैस्तैर्जलधिकलना भङ्गभङ्गैः समानाः उत्तुङ्गैस्तैर्जलधिकलना भङ्गभङ्गैः समानाः उत्तुङ्गैस्तैर्जलधिकलना भङ्गभङ्गैः समानाः आकाशेऽहं स्थितिगतियुतो जात एवं कलङ्की आकाशेऽहं स्थितिगतियुतो जात एवं कलङ्की किञ्चेद्यूयं वितरत भुवि प्राज्ञताम् किञ्चेद्यूयं वितरत भुवि प्राज्ञतां निष्कलङ्काः। अन्तिमं भवति तत्र न्यस्ताक्षरी प्रष्टारः भवन्ति मान्याः रागे वेङ्कटाचार्य महोदयाः ते वसन्ततिलक छन्दसि प्रथमपादे प्रथममक्षरं वि द्वितीयपादे तत्र षष्ठमक्षरं भवति च तृतीयपादे एकादशमक्षरं भवति तं चतुर्थपादे अष्टममक्षरं भवति ताम् एतानि अक्षराणि उपयुज्य तत्र युगादिपर्व वर्णयितुम् आदिष्टवन्तः। विस्तीर्णनूत्नतरपल्लवशोभिशाखम् षड्भिरसैश्च चरितार्थपदार्थयुक्तम् साहित्यगीतसुवचो भरितं त्रिलिङ्गं संवत्सरादितनुतां विजयं सुपर्व संवत्सरादितनुतां विजयं सुपर्व इति अमुम् अवकाशं दत्तवद्भ्यः सर्वेभ्यः गुरुभ्यः एवञ्च विशिष्य अस्माकम् अनुसन्धानप्रकाशन विभागस्य आचार्याः शिवरामभट्टमहोदयाः तेभ्यः एवञ्च सर्वेभ्यः प्रष्टृभ्यः प्रेक्षकेभ्यः मम सप्रश्रयं नमांसि मया समर्प्यन्ते। धन्यवादाः। महान् सन्तोषसमजनि भवन्तः सर्वेपि सहृदयाः रसिकाः अवधानकलायाः रसास्वादं कृतवन्तः। अवधानिनाम् अवधानं धारणा च श्रोतॄणां प्रेक्षकाणां संयमश्च। यतोहि वयं 3 प्रायः आरब्धवन्तः, इदानीं 6 इत्युक्ते
अत्र कियान् परिश्रमः अवधानिना वोढः इति वयं ज्ञातवन्तः। प्रथमम् अवधानम् अनन्तरम् अन्ते धारणा अस्माभिः ज्ञाता। एतादृशं ते चिरं स्मरन्ति, यतोहि तादृशसामर्थ्यं तादृशं वरं च ते प्राप्तवन्तः। एतत् सर्वैः कर्तुं न शक्यते। वयं जानीमः, कदा ऊहितुमपि न शक्नुमः। यदि भवन्तः कदाचित् चिन्तयन्तु, इदानीं प्रेरणां वयं प्राप्तवन्तः, कदाचित् वयम् अद्य कवितां लेखितुम् आरभामहे, तर्हि कदा समाप्तिः भवति इति कदाचित् यदि वयं चिन्तयामः, श्वः पर्यन्तमपि कदाचित् न भवेत्। तथा कदाचित् नाम कष्टं भवति। यस्मिन् पुंभाववाग्देवता सरस्वती विलसति, तादृशः एव कर्तुं शक्नोति। बलात् वयं अहमपि अवधानी भवामि इति यदि प्रवर्तामहे, तर्हि कदाचित् साहसमात्रं भवेत्। अतः कदाचित् पुण्यवशात्, यथा पूर्वम् अवधानिना एव उक्तं, तत्र पितरौ अपि स्तः, सर्वेपि परिवारजनाः अथवा स्वयं ते सर्वेपि भाग्यवन्तः। सरस्वती तादृशी सर्वत्र न विलसति, केषुचिदेव विलसति। तत्र वयं साक्षात् कृतवन्तः। वयं ज्येष्ठान् कदाचित् जानीमः, कदाचित् पश्यामः। अस्मिन् अल्पे वयसि एतावत् सः अधिगतवान्, तेलुगुभाषायां बहूनि अवधानानि कृतवान्, स्वयं उक्तवान्। एवं संस्कृते अपि पूर्वं विद्यापीठेपि अवधानं कृतम्, अग्रेपि अवश्यं करिष्यति। अतः तेन अर्धशतकमिति उक्तं, महोदयः इदानीं शतकमेव ताडयेत् अचिरादेव। तादृशम् अभिलाषं तादृशम् अभिलषामः। धन्यवादः पुनः अनन्तरं भविष्यति। इदानीं तत्र यशवन्तदीक्षितः वस्तुतः अहमेतमत्यन्तम् अल्पमध्यापिपम् परन्त्वयमधिगतवान् अनल्पम्। ईश्वरस्य कृपा इयं भवति। सरस्वती मुखे मुखे विराजते, परन्तु शिष्यादिच्छेत् पराजयमिति अस्माकम् आर्योक्तिः। वस्तुतः अहमेतस्मिन् आयुष्मति सार्थक्यं भजन्तीं ताम् आर्योक्तिम् अहं पश्यन्नस्मि। वस्तुतः भवन्तः अपि सर्वेपि, नाम द्वित्राणां काव्यानाम् आद्यन्तं सर्वश्लोकपरिव्यापि प्रतिभा वैदुष्यं यद् अध्ययनं भवति, तादृशम् अध्ययनं विधाय कोशरताः अमरकोशादिग्रन्थानाम् अध्येतारः यदि भवन्तः वर्षद्वयपर्यन्तम् अवरतः वर्षद्वयम् अमरकोशम् एवं द्वित्रकाव्यानां सम्यक् अध्ययनं नाम आद्यन्तं प्रतिपदव्युत्पत्त्यर्थनिर्धारणपुरस्सरं यद्यधीयते भवत्सु अपि यदि शारदा एतादृशे आयुष्मति वत्से यथा प्रसन्ना वर्तते, तथा भवत्सु अपि सा सर्ववागधीश्वरी सा देवता तत्र प्रसीदति इति मम विश्वासः वर्तते। शिवरामभट्टमहाशयानाम् एतादृशः तत्र नियोगः, तेषां तत्र छात्र प्रेरणार्थं विशिष्य अस्मिन् वर्षे तत्र आरम्भात् अहं पश्यन्नेव अस्मि। नैकविधकार्यक्रमान् छात्राणां तत्र भवतां
प्रतिभाविकासाय भवतां मनसः उल्लास आधानाय एते तत्र रचयन्तः सन्ति। वस्तुतः केषुचित् कार्यक्रमेषु अहमपि सहभागित्वेन आसमिति ममापि तत्र धन्यता अनुभूयते। एवम् अस्मिन् सत्रे भवन्तः यद्यत् दृश्यम् अथवा यद्यत् सारस्वतं महः अनुभूतवन्तः एतत् भवताम् आजीवनमपि तत्र स्मरणपदे स्थिरं स्थास्यति। अतः एतादृश विनूत्न प्रत्न कार्यक्रम रचयितॄणां तत्र मम मित्रमणीनां श्रीमतां शिवरामभट्ट महाशयानां कृते सम्प्रति कार्तज्ञम् आविष्कृत्य अस्य कार्यक्रमस्य आद्यन्तं वस्तुतः एकः महाशयः अयं तत्र शतजनसंवितं कार्यं करोति, बहुविधम् आयोजनं कर्तुं शक्नोति। अतः भवतां हिताय एतत् सत्रं नाम विद्यावारिधिसत्रम् अत्यन्तं सफलमित्यहं तर्कयामि। एवम् अयमपि आयुष्मान् मम छात्रः इति अहं न चिन्तयामि। तदीय अवधानैः तदीय ग्रन्थैश्च अहमपि किञ्चित् शिक्षे। अतः परस्परम् आवां तत्र गुरुशिष्यौ। तत्र क्वचिदंशेण अहं तस्मिन् गुरुत्वं भजामि, क्वचिदंशेण सः मयि गुरुत्वं भजते इति उभयथापि अत्र सार्थक्यमहं सम्पश्यामि। एवं तत्र भरतशर्मा तत्र राजीवलोचन सुतः तस्य नाम पितृपरिश्रमः नाम तत्र वेदवचनमेतत् वर्तते, आत्मा वै पुत्रनामासि इति। नाम पुत्रः जातश्चेत् पितुः आनन्दः न भवति। पुत्रः यदि स्वनेत्रयोः अङ्गणे यदि कीर्तिमान् भवति, कीर्तिमत्तरं कर्म आचरति चेत् तदा पितुः पितृत्वं तत्र सफलं भवति। अतः सफल पितृत्वधर्माणः तत्र राजीवलोचन शर्मा महाशयाः अपि तत्र सपत्नीकाः अभिनन्द्यन्ते। भवतां सुकृतं पुत्ररूपेण सफलं जातम्, ईश्वरः भवत् परिवारे तत्र बाढं प्रसीदतु इत्यहं मनसा अभिनन्द्य शुभाशंसनैः आशास्य च मदीयं वचनं यथा विरमामि। धन्यवादाः। एवं सपत्नीकाः ते अत्रैव सन्ति, तत्र उभावपि तत्र द्वावपि अभिनन्दनीय सत्वौ तत्र वर्तेते। शुभं भवतु। भरतः विशेषतया IKS, ITEP, IPS, IAS इति पदचतुष्टयं भवान् अत्यन्तं सुन्दरतया व्याकरणप्रयोगे तस्य सिद्धता तथा अस्ति। अन्यविषयेषु सः बहु कृतवान्, परन्तु अत्र तु व्याकरणप्रयोगे तस्य किञ्चित् बुद्धिवैभवम् अस्माभिः दृष्टम्। अतः महान् सन्तोषः। भगवान् श्री वेङ्कटेश्वरः भवतः मङ्गलं करोतु। न विद्यते यद्यपि पूर्ववासना गुणानुबन्धि प्रतिभानमद्भुतं श्रुतेन यत्नेन च वागुपासिता ध्रुवं करोत्येव कमप्यनुग्रहम् इति काव्यादर्शस्य वचनं वर्तते। तर्हि न विद्यते यद्यपि पूर्ववासना अस्मासु वर्तते, परन्तु तस्य गुणानुबन्धि प्रतिभानमद्भुतं तस्मिन् वर्तते। मध्ये शिवरामभट्टवर्याः एवं अस्मान् बोधयितुं श्रुतेन यत्नेन च वागुपासिता ध्रुवं करोत्येव कमप्यनुग्रहम् इति दण्डिनः वचनं यद्वर्तते तत् स्मारयितुम् अस्मान् अत्र उपाविश्य सनाधीकृतवन्तः इति अहं सन्तोषम् अनुभवामि। नमः प्रामाण्यवादाय मत्कवित्वापहारिणे तावत्पर्यन्तं जानामि।
ततः पश्चात् अद्यैव नमस्कृत्य बहुकालानन्तरं पुनः श्लोकस्य रचना जाता विधिवाद नमस्तुभ्यं मद्विधिं परिवर्त्यताम् इति नमस्कृत्य पुनः अहं किञ्चित् प्रयत्नं कृतवान् सत्यः पूर्ण धारणारणजयध्वानाङ्कितः केसरी सत्यः पूर्ण धारणारणजयध्वानाङ्कितः केसरी दिक्पाला इव वेष्टिताः सः अष्टौ ग्रहाः इति उक्तवान् परन्तु वयं चिन्तयामः अष्टदिक्पालाः इति वयं चिन्तयामः दिक्पाला इव वेष्टिताः गणपतौ स्वात्मानमारोपिताः गणपतौ स्वात्मानम् आरोपिताः इत्युक्ते महाभारतस्य लेखकः यः गणपतिः वर्तते तस्मिन् स्वात्मानम् आरोप्य बहवः लिखितवन्तः पुनश्च गणपतौ स्वात्मानम् आरोप्य वयमेव अवधानं कृतवन्तः इति केचन चिन्तयन्तः सन्ति तथापि विलसन्ति पुनः प्रष्टारः दिक्पाला इव वेष्टिताः प्रष्टारः प्रष्टारः परिभावना परिकरालङ्कार भूषोज्ज्वलान् प्रश्नान् एते प्रश्नाः परिभावना परिकरालङ्कार भूषोज्ज्वलान् प्रश्नान् प्रश्नान् शौकगिरः प्रपूर्य भरतो ब्रह्मेव राराज्यते प्रश्नान् शौकगिरः प्रपूर्य भरतो ब्रह्मेव राराज्यते इति अभिनन्दनं ज्ञापयन् शिवरामभट्टमहोदयाय पुनः अहं धन्यवादान् समर्पयन् समवेतेभ्यः पंडितेभ्यः उपस्थितेभ्यः सर्वेभ्यश्च कार्तज्ञमाविष्कर्यन् अहं विरमामि नमस्काराः धन्यवादाश्च भवतः श्लोके स्वात्मानम् आरोपितुम् इति वदतु तत्र परिष्कारः कश्चन भवति स्वात्मानम् आरोपिताः इति न भवति स्वात्मारोपिताः इति समासे भवितुम् अर्हति अस्तु सम्यक् शोभ्रताम् धन्यवादाः सर्वेभ्यः कविपुङ्गवेभ्यः अवधानिसहितेभ्यः